प्रिय भक्तजनों, आज मैं आपको सभी संकटों को समाप्त करने वाला, सभी दुखों को दूर करने वाला ऐसा हनुमान मंत्र बताऊंगी जिसके 108 बार जाप या श्रवण करने से मनुष्य सभी प्रकार के संकटों से मुक्त हो जाता है। इस मंत्र को भोजपत्र पर लिखकर अपने पास रखने पर भी संकट आपको छू नहीं सकता। भक्तजनों, आइए इस परम शुद्ध चमत्कारी हनुमान जी के इस मंत्र का 108 बार श्रवण करते हैं। ओम नमो हनुमंताय महाबलाय पराक्रमाय सुप्रजल्लाय स्वाहा। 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 ॐ नमो हनुमन्ताय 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 महाबलाय पराक्रमाय सुप्रजल्।